ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु ठञधिकारस्य कालाधिकारप्रकरणे भवामः। प्रकरणस्यास्य प्रथमः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तत्र वयं अतः परं ठञेव नाम तदर्हति इत्यस्य प्रवञ्चनात् अनन्तरं ठञ प्रत्ययः एव अग्रे औत्सर्गिकः प्रवर्तते इति। तस्मिन् क्रमे पारायणतुरायणचान्द्रायणं वर्तयति इति सूत्रम् अस्माभिः पठितं। पारायणं वर्तयति इति पारायणिकः छात्रः, तुरायणं वर्तयति इति तौरायणिकः यजमानः इति। तुरायणं यज्ञविशेषः इति। चान्द्रायणं वर्तयति इति चान्द्रायणिकः इति उदाहरणानि अस्य सूत्रस्य साधितानि। तदनन्तरं संशयमापन्नः इति सूत्रं पठितं। संशयति द्वितीयान्तात् आपन्नः इत्यस्मिन् अर्थे ठञ् प्रत्ययः भवति इति तस्य अर्थः संशयविषयीभूतः अर्थः सांशयिकः भवति इति। आम्, अत्र विशेषः एषः आसीत्, संशयाधारभूतः यः सन्देहस्य कर्ता सः सांशयिकः इति न, संशयविषयीभूतः अर्थः यः सः सांशयिकः भवति इति तत्र पठितं। तदनन्तरं योजनं गच्छति इति सूत्रं पठितं। योजनं गच्छति इत्यस्मिन् अर्थे योजनशब्दात् ठञ् भवति, यौजनिकः इति रूपं सिद्धं भवति। ततः वार्तिकम् एकं पठितं, क्रोशशतयोजनशतयोरुपसङ्ख्यानम् इति। तत्र क्रोशशतं गच्छति क्रौशशतिकः इति उदाहरणं भवति। योजनशतं गच्छति योजनशतिकः इति च उदाहरणान्तरं भवति। आभ्यां ठञ् प्रत्ययः एतेन वार्तिकेन भवति। तदनन्तरं वार्तिकान्तरं पठितं, ततोऽभिगमनम् अर्हति इति च वक्तव्यम्। ततः अभिगमनम् अर्हति इत्यस्मिन् अर्थे तत्र क्रोशशतशब्दात् योजनशतशब्दात् च ठञ् प्रत्ययः भवति अस्मिन् अर्थे अपि। समीचीनं। तत्र उदाहरणस्तु समानः। क्रौशशतिकः भिक्षुः, यथा पूर्वं क्रौशशतिः इति रूपं साधितं तद्वत् तत्रापि। यौजनशतिकः आचार्यः, एवं रीत्या द्वितीयम् उदाहरणम् अस्य वार्तिकस्य पठितं। ततः पथः ष्कन् इति सूत्रं पठितं। पन्थानं गच्छति इति पथिकः। शो ङीषर्थः अर्थात् षित्करणं तत्र ङीषनिमित्तं भवति, अतः पथिकी इति स्त्रियाम् उदाहरणं सिद्धं भवति। ततः पन्थोणनित्यम् इति उदाहरणम् अस्माभिः पठितं। पन्थानं नित्यं गच्छति इत्यस्मिन् अर्थे तत्र पथिन् शब्दात् तत्र णप्रत्ययः भवति। पुल्लिङ्गे पान्थः, स्त्रीलिङ्गे पान्था इति उदाहरणं भवति। ततः उत्तरपथेनाहृतं च इति सूत्रम् अग्रिमम् अस्माभिः पठितम्। उत्तरपथेन आहृतम् अथवा उत्तरपथेन गच्छति इत्यस्मिन् अर्थे ठञ् भवति इति तस्य अर्थः। उत्तरपथेन आहृतम् औत्तरपथिकम्, उत्तरपथेन गच्छति औत्तरपथिकः इति उदाहरणद्वयम् अस्य सूत्रस्य साधितम्। अत्र वार्तिकं पठितम्।
आहृतप्रकरणे वारिजङ्गलस्थलकान्तारपूर्वादुपसङ्ख्यानम् इति। अस्मिन् आहृतप्रकरणे तत्र वारि जङ्गल स्थल कान्तार पूर्वशब्दस्य नाम एते शब्दाः पूर्वं भवन्ति यदा पथिनशब्दस्य तादृशस्य पथिनशब्दस्यापि ग्रहणं कर्तव्यम्। तेन वारिपथिकं जाङ्गलपथिकः स्थालपथिकः कान्तारपथिकः इत्यादीनि उदाहरणानि अपि सिद्ध्यन्ति, साधितानि च अस्माभिः। तदनन्तरं सूत्रं पठितं कालात्। पञ्चमाध्यायस्य प्रथमपादस्य सप्तनवतितमं सूत्रं यावत् अस्य सूत्रस्य अधिकारः भवति इति च अस्माभिः तत्र दृष्टम्। तत्र व्युष्टादिभ्योऽण् इत्यतः पूर्वम् अयम् अधिकारः इति उक्तम्। तदेव सप्तनवतितमं सूत्रम् इदमेव, किं व्युष्टादिभ्योऽण् इति। सम्यक्। तदनन्तरं तत्र सूत्रम् अस्माभिः पठितं तेन निर्वृत्तम् इति। तत्र अह्ना निर्वृत्तम् आह्निकम् इति अस्माभिः उदाहरणम् अस्य सूत्रस्य पठितं तेन निर्वृत्तम् इत्यस्य। नाम कालवाचकात् तृतीयान्तात् निर्वृत्तम् इत्यस्मिन् अर्थे ठञ् प्रत्ययः भवति, तस्य अर्थः आह्निकम् इति रूपम् अस्माभिः साधितम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तेन निर्वृत्तं तृतीयान्तान् निर्वृत्तम् इत्यर्थे ठञ् स्यादित्यर्थः, आह्निकमिति अह्नष्टखोरेव इति नियमान्नटिलोपः इति एतावान् विषयः अस्माभिः तत्र तेन निर्वृत्तम् इत्यस्मिन् सूत्रे गते पाठे च पठितः। अयं कालाधिकारप्रकरणस्य अस्य तत्र द्वितीयः पाठः सम्पन्नः। अधुना क्षन्तव्यः, प्रथमः पाठः सम्पन्नः। अधुना तद्धितेषु ठञधिकारस्य कालाधिकारप्रकरणस्य अस्य द्वितीयः पाठः आरब्धः भवति। तत्र अग्रे अस्माभिः अधुना सूत्रं पठ्यते। तमधीष्टो भृतो भूतो भावी इति। सूत्रे पदच्छेदः द्रष्टव्यः। प्रथमं पदं भवति तम्, तद् इति दकारान्तस्य द्वितीयाविभक्तेः एकवचनान्तम् इदं भवति। अधीष्टः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। भृतः इत्यपि प्रथमान्तं भवति। भावी इत्यपि नैव, भूतः इत्यपि प्रथमान्तं भवति। भावी भाविन् इति शब्दस्य प्रथमाविभक्तेः एकवचने भवति, इत्यपि तत्र प्रथमा इत्यपि पुल्लिङ्गस्थः भावी इति शब्दः भवति। समीचीनं। प्रकृते कालात् ठञ् प्रत्ययः परश्च क्षन्तव्यः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते अधिकाराः अनुवर्तन्ते। समीचीनं। ततः तत्र व्याख्यात्रा किमुच्यते तत् पश्यामः। व्याख्याता सूत्रार्थं कथयन्नस्ति तत् पश्यन्तु। द्वितीयान्तात् अधीष्टादिषु अर्थेषु ठञ् स्यादित्यर्थः। एवं किल, अधीष्टादिषु अर्थेषु द्वितीयान्तात्
ठञ् इति प्रत्ययः भवति इति सूत्रस्य अर्थः भवति। समीचीनम्। इन् अधिष्ठादयः अर्थाः, एतेषाम् अर्थः कः? तत्र पश्यन्तु, मूले पश्यन्तु, व्याख्याता तत्र इङ्गितं कुर्वन् अस्ति, व्यापारित इति मूले पश्यन्तु। अधीष्टः सत्कृत्य व्यापारितः, व्यापारितो नाम प्रेरित इत्यर्थः, नाम प्रेरितः इति अर्थः तत्र गृह्यते। सत्कृत्य प्रेरितः, सत्कृत्य नाम तस्य सत्कारं कृत्वा प्रेरणा प्रदत्ता इति। सत्कारपूर्वक कार्ये कस्यचित् सत्कारपूर्वकं कार्ये कस्यचित् कार्ये नियोजनम् इति वा। इदम् अधिष्ठत्वं तत्र विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नपरार्थनेषु लिङ् इति सूत्रपठनवेलायां तत्र तिङन्ताधिकारे अपि पठिष्यते। एवं किल। अग्रे कथयति, इति अधिष्ठशब्दस्य अर्थः ज्ञातः। एतेषाम् अर्थाः अत्र सम्यक्तया ज्ञातव्याः, यतोहि अग्रिमेषु सूत्रेषु अस्य एतेषां पदानाम् अनुवर्तनं भविष्यति। सम्यक्। अग्रे कथयति, तादृश एवेति। आम्, ततः पूर्वं मूले किमपि इतोपि उक्तं वर्तते, पश्यामः। भृतः वेतनेन क्रीतः, वेतनेन यः क्रीतः भवति, वेतनं दद्मः, स्वीकुर्मः, आगच्छ अत्र कार्यं कुरु, एवं रीत्या अस्य क्रयणं कृतं भवति। अथवा वेतनेन यः कोऽपि क्रीतः सः भृतः इति भवति। अग्रे सूत्रे शब्दः वर्तते भूतः। भूतः स्वसत्तया व्याप्तकालः इति कथयति। स्वसत्तया व्याप्यमानकालः इत्यर्थः। एवं किल। नाम स्वसत्ता, भूसत्तायाम् इत्युच्यते खलु, स्वसत्ताद्वारा यः कालः व्याप्तः भवति, नाम यद् जातं भवति, भूतकालः अत्र विवक्षितः। एवं खलु। कथयति, मासम् अधीष्ट इत्यादौ कालाध्वनोः इति द्वितीया। भावी शब्दस्य अर्थः न उक्तः वा? आम्, उक्तः। भावी शब्दविषये व्याख्यात्रा न चर्चा कृता, अस्तु, चिन्ता नास्ति, मूले पश्यामः। भावी तादृशः एव अनागतकालः इति। नाम तादृशः एव अनागतकालः, कीदृशः? तदेव स्वसत्तया अनागतकालः इति भावः, अर्थात् भविष्यत्कालः इति अर्थः। स्वसत्तया व्याप्तः यः भविष्यत्कालः, सः कालः भावीकालः, भावी इत्युच्यते, अर्थात् भविष्यत्कालः इत्युच्यते। अनागतकालः इत्युच्यते, नाम यः नागतः अस्ति एतावता, सः भावीकालः इति भावः। एवं खलु। तर्हि तत्र साक्षात् भविष्यतः एव आरोपः अत्र न क्रियमाणः अस्ति, परन्तु यः कालः एतावता न उपस्थितः वर्तते, तर्हि एतावता यः कालः उपस्थितः एव नास्ति, सः भविष्यत्कालः एव खलु। अतः तत्र उच्यते अपि खलु, भविष्यति गम्यादयः, गमिगामि इत्यादयः तत्र पठ्यन्ते, परन्तु भाविशब्दस्तु तत्र नास्ति। सः प्रसङ्गः अपि भिन्नः, परन्तु प्रकृते भाविशब्दः नाम अनागतकालः, यः कालः एतावता न आगतः वर्तते, तर्हि भविष्यत्कालः एव एतावता वर्तमाने नागतः भवति खलु, सः भाविशब्देन अत्र ज्ञेयः। समीचीनम्। अग्रे कथयति, तत्र मूले पश्यन्तु, मासम् अधीष्टः, मासिकः, अध्यापकः, तत्र कथयति, तत्रैव व्याख्यातः उक्तं, मासम् अधीष्ट इत्यादौ कालाध्वनौ इति द्वितीया, नाम सर्वत्रापि अत्र द्वितीया,
कालाध्वनोरत्यन्तसंयोगे च इति अस्माभिः तत्र विभक्त्यर्थप्रकरणे यत् सूत्रं पठितं तत् सूत्रम् अत्र स्मर्तव्यम्। समीचीनम्। ततः अग्रे तत्र उदाहरणानि पश्यामः। व्याख्यात्र उदाहरणानां चर्चा न कृता, वयम् उदाहरणानि साधयामः। औत्सर्गिकः ठञ् भवति इत्यपि ज्ञायते एतेन सूत्रेण। तम् अधीष्टः, तं भृतः, तं भूतः, तं भावी इत्यस्मिन् अर्थे, इत्येतेषु अर्थेषु कथयति। मूले पश्यन्तु। मासम् अधीष्टः, मासिको अध्यापकः। पश्यन्तु, सत्कृत्यव्यापारितः सत्कारादिकं कृत्वा कृपया आगच्छतु महोदय, पाठयतु इति उक्तम्। अतः प्रकृते मास इति कालवाचकात् शब्दात् अधीष्टः कीदृशात् द्वितीयान्तात् मासम् अधीष्टः इत्यस्मिन् अर्थे ठञ् प्रत्ययः मास ठञ् मासिक ठस्य इकादेशः पर्जन्यलक्षणप्रवृत्त्या आदिवृद्धिः अलोपः मास इक मासिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति मासिकः इति रूपं सिद्धं भवति। समीचीनम्। ततः मासं भृतः खलु, नाम तदेव मासं यावत् वेतनं दत्वा क्रीतः। तर्हि प्रकृतेपि मास इति द्वितीयान्तात् ठञ् प्रत्ययः मासिकः। मासिकः कर्मकरः। मासं भृतः कः? मासिकः कर्मकरः। मासं भृतः इत्यस्य उदाहरणम् इदं वर्तते। किं? मासिकः इति मासिकः कर्मकरः इति सर्वत्र मासिकः इत्येव उदाहरणं दीयमानं वर्तते, परन्तु अर्थभेदः वर्तते। यस्मात् ठञ् सः तु कालवाचकः शब्दः एव अपेक्षितः, मासशब्दश्च अत्र कालवाचकः। सम्यक्। एवं च अग्रे मासं भूतः मासिकः व्याधिः। मासं यावत् कालः सञ्जातः तथापि एषः व्याधिः अस्ति एव, अथवा मासं यावत् प्रवृत्तः शरीरे, मासं यावतस्य प्रवृत्तिः दृष्टा, अतः अयं व्याधिः मासिकः व्याधिः भवति। तदेव मासशब्दात् औत्सर्गिकः ठञ् तमधीष्टो वृतो भूतो भावी इत्यनेन अतः मासिकः इति सिद्धं भवति। समीचीनं। ततः मासं भावी मासिक उत्सवः इति अग्रिमम् उदाहरणं दीयते। अयम् उत्सवः वर्तते, एषः मासं यावत् प्रवर्त्स्यति। एवं खलु, नाम अधुना आरब्धः, परन्तु अस्य उत्सवस्य कालः मासात्मकः वर्तते, स च अनागतः वर्तते, भविष्यति वर्तते। अतः अयम् उत्सवः मासिकः उत्सवः वर्तते इति भावः। समीचीनम्। ततः मासाद्वयसि यत्क्षयम् इति अग्रिमं सूत्रं वर्तते। तत्र मासात् इति पञ्चम्यन्तं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं। वयसि, वयस् इति शब्दस्य सप्तम्यन्तं सप्तमी विभक्तेः एकवचने इदं पदं भवति। यत्क्षयं, यच्च खञ्च, यत्क्षयं इतरेतरयोगद्वन्द्वः अत्र भवति। सम्यक्। तमाधीष्टो भृतो भूतो भावी अस्मात् सूत्रात् भूतः इत्यस्य अनुवर्तनं भवति। तत्र व्याख्याता कथयति, पश्यन्तु। अत्र भूत इत्येव अनुवर्तते व्याख्यानात्। गतसूत्रात् प्रकृते केवलः भूत इत्यस्य इति पदः, केवलं भूत इति पदमेव अनुवर्तते। सम्यक्। कुतः? व्याख्यानात्। ततः अग्रे उच्यते मासशब्दात् सूत्रस्य अर्थः
उच्यमानः वर्तते, परन्तु अन्येपि शब्दाः अत्र अथवा सूत्राणि अनुवर्तन्ते। कालात् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एतेषामपि सर्वेषाम् अत्र अनुवर्तनं भवत्येव। सम्यक्। अग्रे कथयति मासशब्दात् द्वितीयान्तात् भूत इत्यर्थे यत्खयों स्तः वयसि गम्ये इत्यर्थः। एवं खलु, यत्खयों प्रत्ययौ भवतः वयसि गम्यमाने। वयः अस्माभिः ज्ञायते एव, अवस्थाविशेषः एवं किल। ततः सूत्रार्थः ज्ञातः। उदाहरणानि पश्यामः। उदाहरणानां विषये व्याख्यात्रा चर्चा न कृता, मूले पश्यन्तु। मासं भूतः मास्यः यतः पक्षे मास य मास्यः मासं भूतः मासीनः इति। व्याकरण स्वाध्यायस्य मासीनः वर्गः अयम्, अर्थात् एकमासं यावत् प्रवृत्तः, अधुना सम्पन्नः वर्तते, यतः भूते एव भवति, अथवा मास्यः वर्गः इति वा वक्तुं शक्यते। मासाद्वयसि यत्खयोम् इति एतावान् एव विशेषः अस्मिन् सूत्रे भवति। एवं किल। इदानीम् अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं वर्तते द्विगोर्यपु इति। सूत्रस्य पदच्छेदः। द्विगोः इत्येकं पदं पञ्चम्यन्तं पदं भवति। यप् यप् इति प्रथमान्तं। किं किम् अनुवर्तते? व्याख्याता इङ्गितं करोति। अनुवर्तते इति मूले पश्यन्तु। मासाद्वयसि इत्यनुवर्तते, तस्य अनुवर्तनमत्र भवति इति। ततः तमधिष्ठो भृतो भूतो भावी अस्मात् सूत्रात् अत्रापि केवलः भूतः इत्येव अनुवर्तते। कालात् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते च सर्वेपि अत्र अनुवर्तन्ते। सम्यक्। ततः प्रकृते अग्रे कथयति। मासान्तात्, नाम सूत्रार्थं कथयन् अस्ति। अनुवर्तते इति उक्तम्। अहं मासान्तात् द्विगोर्भूतः इत्यर्थे, भूतः इत्येव अनुवर्तते, इदमपि व्याख्यानात्। इत्यर्थे यप् स्यात् वयसि गम्ये इत्यर्थः। यप् इति प्रत्ययः भवति वयस्यर्थे गम्यमाने इति। सम्यक्। तर्हि तत्र द्वौ मासौ भूतः द्विमास्यः इति उदाह्रियते। द्वौ मासौ भूतः द्विमास्य, तत्र द्विमास इति अनयोः पदयोः तद्धितार्थोत्तरपदसमाहारे च इत्यनेन समासः भवति। ततः समस्तपदात् यप् प्रत्ययः द्विमास य, अलोपः द्विमास्य द्विमास्य, द्वौ मासौ भूतः द्विमास्यः, उत्सवः वा अथवा यः कोऽपि वा इति द्विमास्यः रूपमपि अत्र सिद्धं भवति। समीचीनम्। ततः अग्रिमं सूत्रम् अधुना पश्यामः। अस्मिन् सूत्रे अयमेव विशेषः। सूत्रं वर्तते षण्मासाण्यच्च इति। सम्यक्। प्रकृते पदच्छेदः द्रष्टव्यः। षण्मासात् इति एकं पदं वर्तते, पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। ण्यत्
इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययं भवति। द्विगोर्यप् इत्यस्मात् सूत्रात् यप् इत्यनुवर्तते। मासाद् वयसि यत्खञम् इत्यस्मात् सूत्रात् वयसि इति अनुवर्तते। कथयति तदेव वयसि इत्येव, तस्यैव गतसूत्रात् अनुवर्तनं भवति इति भावः। सम्यक्। तमधीष्टो भृतो भूतो भावी इत्यस्मात् भूतः एतस्य एव केवलस्य अनुवर्तनं भवति। सम्यक्। ततः कालात् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते। सम्यक्। व्याख्यात्र सूत्रस्य अर्थः उच्यते। तत्र मूले इतोपि उक्तं पश्यन्तु, यबप्यनुवर्तते नाम द्विगोर्यप् इत्यस्मात् तस्यापि अनुवर्तनं भवति इति भावः। चा ठञ् प्रकृते चकारग्रहणात् ठञः अपि अनुवर्तनं भवति इति। सम्यक् कथयति व्याख्याता अग्रे। षण्मास यबप्यनुवर्तते व्याख्यात्र पश्चात् कथ्यते। अस्तु अस्तु। ततः पूर्वं किं कथयन् अस्ति पश्यामः। षण्मासशब्दात् भूतः इत्यर्थे ण्यत् नाम ण्यत् इति प्रत्ययः स्यात् वयसि गम्ये इत्यर्थः, वयसि गम्यमाने इति। तत्र अग्रे कथयति, अत्र चकारात् सन्निहितस्य यपोनुकर्षणे ण्यत् यपावेव स्याताम्। नाम चकारात् सन्निहितस्य यपः अनुकर्षणे नाम यपः अनुकर्षणे सति ण्यत् यपावेव स्यातां नाम ण्यत् प्रत्ययः यप् प्रत्ययश्च एव स्यात्, एतौ द्वौ एव स्यातां, न तु ठञपि, परन्तु ठञ् तु न स्यात्। इष्यते तु ठञपि, ठञः अपि अनुवर्तनमत्र इष्यते। तत्राह तत्र कथयति, यबप्यनुवर्तते इति नाम यप् इति प्रत्ययः अपि अत्र अनुवर्तते। कुतः? स्वरितत्वादिति भावः। स्वरितत्वात्। एवं खलु। परन्तु पूर्वं किमुक्तवान्, अत्र चकारात् सन्निहितस्य यपोनुकर्षणे ण्यत् यपावेव स्यातां न तु ठञपि, इष्यतु ठञपि। तत्र यबप्यनुवर्तते इति नाम यपः अपि अनुवर्तनं भवति, नाम यप् स्वरितः वर्तते सः स्वरितत्वात् अनुवर्तते। सः स्वरितत्वात् अनुवर्तते, तर्हि चकारः कुतः तदेव कथयति अग्रे। तर्हि चकारः किमर्थ इत्यत आह, चकारस्य अपेक्षा का? चकारस्तु भोः ठञर्थः, अतः कथयति चाठञ्ति नाम चकारात् अत्र ठञः अपि अनुवर्तनं भवति इति। अतः त्रयः प्रत्ययाः अत्र भवन्ति, ण्यत् यप् ठञ् इति। अतः त्रैरूप्यम् अत्र लप्स्यते। कथयति तदेव, तथा च ण्यत् यप् ठञ् इति त्रयः प्रत्ययाः फलिताः, नाम त्रयः प्रत्ययाः अत्र भवन्ति इति भावः। इति सूत्रस्य अस्य अर्थः। सम्यक्। तत्र सूत्रम् उदाहरणं, त्रीणि उदाहरणानि दीयन्ते। प्रथमम् उदाहरणं वर्तते षण्मास्यः इति। कथं विग्रहः? षण्मासान् भूतः, एवं रीत्या विग्रहः। विग्रहः समानः, प्रत्ययभेदेन रूपभेदः भवति, तावदेव। अतः तत्र षण्मासशब्दात् यति सति षण्मास्यः इति रूपं सिद्धं भवति। षण्मासय भत्वात् अलोपः, षण्मासुय षण्मास्य सुप्रत्ययः सस्यऋत्वविसर्गे सति षण्मास्यः इति सिद्ध्यति। सम्यक्। ततः षाण्मास्यः
इति षण्मास्यः इति प्रयोगस्तु यपि सति सिद्धः यप् प्रत्ययपक्षे, एवं खलु। यतः आदिवृद्धिर्न भवति। ण्यति सति तु षाण्मास्यः इति भवति। ण्यतः य अवशिष्यते सः णित् वर्तते, अतः आदिवृद्धिः तत्र फलं भवति। अतः षाण्मास य अलोपः, षाण्मास् य षाण्मास्य, ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति षाण्मास्यः इति रूपं सिद्धं भवति। समीचीनम्। एवञ्च षाण्मासिकः इति तृतीयं रूपं तत्र सिद्ध्यति। तत्र षण्मास इति शब्दात् ठञ् प्रत्ययः अपि भवति, अतः आदिवृद्धौ सत्यां तदेव इकादेशः भवति। षाण्मास इक षाण्मासिक अलोपे सति षाण्मासिकः इति रूपं सिद्धं भवति। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अधुना वयम् अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं वर्तते अवयसि ठञ्श्च इति। न वयः अवयः तस्मिन् अवयसि इति सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। सम्यक्। ठन् इति द्वितीयं पदं भवति, प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तम् इदं पदं भवति। च इति अव्ययपदं भवति। समीचीनम्। तत्र प्रकृते षण्मासाण्यच्च इत्यस्मात् सूत्रात् षण्मासात् यत्, एवं खलु। नैव गतसूत्रे मया तत्र सत्यं गतसूत्रेण प्रत्ययत्रयं खलु विहितं। ण्यत् यप् ठञ्, सम्यगेव उक्तं। प्रकृते षण्मासाण्यच्च इत्यस्मात् सूत्रात् षण्मासात् इति अनुवर्तते, एवं खलु। अपि च ण्यतः नाम ण्यतः अपि अनुवर्तनं भवति वा न वा इति तु द्रष्टव्यं। ततश्च तमधिष्ठो भृतो भूतो भावी इत्यस्मात् सूत्रात् केवलः भूतः इत्येव अनुवर्तते व्याख्यानात्। तच्च व्याख्यानं तद् भाष्यादिग्रन्थान् अनुसृत्य आश्रीयते। ततः कालात् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः एते च अधिकाराः, अपि च समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र अनुवर्तन्ते। सम्यक्। ततः षण्मासशब्दात् नाम सूत्रार्थः क्रियमाणः अस्ति, तत् पश्यन्तु। चाण्यत् ण्यतः अपि अनुवर्तनं भवति, नाम प्रकृते चकारग्रहणसामर्थ्यात् ण्यतः अपि अनुवर्तनं भवति इति बोध्यं। सम्यक्। तर्हि प्रकृते तदेव सूत्रार्थः अस्ति उच्यमानः व्याख्यात्रः। कथयति षण्मासशब्दात् द्वितीयान्तात्, कीदृशात् द्वितीयान्तात्, भूते अवयसि भूतार्थे एव अत्र प्रत्ययः भवति, परन्तु वयोवाचकः न, वयोवाचकत्वं नात्र अपेक्षितं। कथयति भूते अवयसि ठन् च स्यादित्यर्थः, नाम ठन् इति प्रत्ययः अपि स्यात् इति अर्थः। चात् ण्यत्तु भवति एव, नाम ठन् अपि भवति ण्यत् अपि भवति, प्रत्ययद्वयं प्रकृते भवति। अतः तत्र सूत्रार्थः उच्यते। अधुना षण्मासिको व्याधिः षाण्मास्यः, क्षन्तव्य, सूत्रार्थानाम् उदाहरणम् उच्यते। उदाहरणं द्वयं वर्तते। षण्मासिकः व्याधिः षण्मास्यः, न षण्मास्यः व्याधिः वा इति। व्याधिः इति अपि अपरेण उदाहरणेन विशेष्यं योजनीयं। तर्हि षण्मासं
षण्मासान् भूतः इत्यस्मिन् अर्थे षण्मास इति द्वितीयान्तात् ठञ् प्रत्ययः तस्य इकादेशः ठैन ठन् ठन् इति प्रत्ययः ठनः इकादेशः आदिवृद्धिः अत्र न भवति अतः षण्मासिकः इति रूपं सिद्धं भवति व्याधिशब्दश्च वयोवाचकः नास्ति अत एव अवयसि इत्युक्तम् पक्षे ण्यत् अपि भवति इति कृत्वा ण्यति सति तत्र आदिवृद्धिस्तु भविष्यति षाण्मास य षाण्मास् य षाण्मास्य ततः सुप्रत्ययः सस्य ऋत्वविसर्गे सति षाण्मास्यः इति उदाहरणं तत्र भवति सिद्धम् समीचीनम् ततः अत्र अग्रिमम् उदाहरणं नैव अग्रिमं सूत्रं पठ्यते अस्मिन् सूत्रे एतावानेव विशेषः दृष्टः सूत्रं वर्तते समायाः खः इति सूत्रस्य पदच्छेदं पश्यामश्चेत् समायाः इति समा इति आकारान्तस्त्रीलिङ्गशब्दस्य तत्र पञ्चमी विभक्तेः एकवचनं भवति खः खः इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति सम्यक् प्रकृते कथयति व्याख्याता पश्यन्तु मण्डूकप्लुत्या तमधीष्टो भृतो भूतो भावी इति कृत्स्नमेव अनुवर्तते कृत्स्नमेव सूत्रम् अनुवर्तते नाम एतावता तत्र द्वित्रेषु सूत्रेषु अस्माभिः दृष्टं यत् केवलस्य भूतः इत्यस्य एव अनुवर्तनं भवति कुतः व्याख्यानात् यतः तत्र अन्येषु अर्थेषु प्रत्ययाः नापेक्षिताः आसन् परन्तु इतः अग्रे अथवा अत्र सूत्रे तमधीष्टो भृतो भूतो भावी इति समग्रमेव सूत्रमपेक्षितं तत्र विद्यमानाः सर्वेपि अर्थाः अत्र अपेक्षिताः तम् इति द्वितीयान्तमपि अपेक्षितम् अतः मण्डूकप्लुत्या मण्डूकप्लुतगतिन्यायः सूत्रेषु अनुवृत्तिविषये प्रसिद्धः वयं जानीमः अतः तस्यापि अत्र अनुवर्तनं भवति न तस्य न्यायस्य अत्र प्रवर्तनं भवति प्रवृत्त्या समग्रमपि सूत्रमत्र अनुवर्तते इदमपि व्याख्यानात् समीचीनं ततः सूत्रार्थः अस्ति उच्यमानः व्याख्यात्रा तत् पश्यन्तु कथयति तत्र समाशब्दात् द्वितीयान्तात् अधीष्टादिषु अर्थेषु खः स्यादित्यर्थः समा इति द्वितीयान्तशब्दात् अधीष्टादिषु अर्थेषु नाम तम् अधीष्टः तं भृतः तं भूतः तं भावी इत्यादिषु अर्थेषु चत्वारोऽपि अर्थाः अत्र परिगणिताः तेषु अर्थेषु खप् प्रत्ययो भवति इति भावः सम्यक् तत्र उदाह्रियते मूले पश्यन्तु एकेन वाक्येन उदाहरणं प्रस्तुतं वर्तते समामधीष्टः भृतः भूतः भावी वा समीनः इति एवं किल तत्र समा इति शब्दः स्त्रीलिङ्गेपि भवति पुल्लिङ्गेपि भवति अयं शब्दः तत्र संवत्सरवाचकः भवति समीचीनम् अतः समा ख तस्य ईनादेशः यस्य चैतन्येन समा इत्यत्र यः मकारोत्तरवर्ती आकारः तस्य लोपः भवति सम ईन समीन सुप्रत्ययः सस्य ऋत्वविसर्गे सति समीनः इति रूपं सिद्धं भवति समीचीनम् आम् ततः अग्रे सूत्रम् अत्र पठामः अस्मिन् सूत्रे तु एतावानेव विशेषः सम्पन्नः अग्रे सूत्रमस्ति द्विगोर्वा इति तत्र द्विगोः इति एकं पदं पञ्चम्यन्तं पदं भवति वा इति अव्ययपदं भवति अपरं समीचीनं तत्र समायाः खः इति समग्रमपि सूत्रम् अनुवर्तते तमाधीष्टो भृतो भूतो भावी
इत्यपि समग्रं सूत्रम् अनुवर्तते। ततः कालात् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते। समीचीनम्। ततः सूत्रार्थः चिन्तनीयः। मूले कथयति पश्यन्तु। समायाः खः इत्येव, नाम समा इत्यस्मात् शब्दात् खः प्रत्ययः भवति, परन्तु यदि समाशब्दः तत्र द्विगुसमासे प्रयुक्तः वर्तते तदा तु विकल्पेन भवति इति। समीचीनं। व्याख्याता किं कथयति पश्यामः। तथा च समान्तात् द्विगोः, नाम कीदृशः द्विगुः अपेक्षितः? समान्तः द्विगुः अपेक्षितः। तस्मात् द्विगोः द्वितीयान्तात्, सः द्वितीयान्तः अपेक्षितः। खो वा स्यात्, नाम ख प्रत्ययः भवति, विकल्पेन भवति। एवं खलु? तर्हि विकल्पेन भवति तर्हि पक्षे किं भवति? पक्षे औत्सर्गिकः प्रत्ययः भवति। पक्षे ठञ् इति फलितं, पक्षे ठञ् अपि भवति इति भावः। सम्यक्। अग्रे तत्र कथयति व्याख्याता कञ्चन कोशविशेषं कथयन्नस्ति न, लिङ्गानुशासनमपि कोश वाक्यमपि कथयति। समाशब्दविषये कथयति। अप्सुमनः समासिकतावर्षाणां बहुत्वं च, नाम अप् शब्दः, सुमनस् शब्दः, समाशब्दः, सिकता शब्दः, वर्षा शब्दः, एते शब्दाः स्त्रीलिङ्गे अपि च बहुवचने च भवन्ति इति लिङ्गानुशासनम्, इति लिङ्गानुशासने उच्यते। एवं खलु? कथयति हायनो स्त्री शरत्समाः इत्यमरः इति। हायनशब्दः अस्त्री, नाम स्त्रीलिङ्गे न भवति। शरत्समाः समाशब्दश्च तत्र स्त्रीलिङ्गे भवति इति अमरकोशे उक्तम्। इति लिङ्गानुशासनानुसारम् अमरकोशानुसारं च स्त्रीलिङ्गे अयं समाशब्दः भवति। सम्यक्। अग्रे कथयति समान् समा विजायते इति सूत्रात् एकवचनमप्यस्ति। समां समा विजायते, बहुवचनान्त एव न, एकवचनान्तः अपि अयं शब्दः प्रयुज्यते। समां समा विजायते इत्यत्र एकवचनान्ततया समाम् इति अस्य प्रयोगः दृश्यते। अतः एकवचनान्ततया अपि प्रयुज्यते, बहुवचनान्ततया तु अस्त्येव। सम्यक्। कुर्वन्नेवेह कर्माणि जिजीविषेच्छतं क्षमाः इत्यत्र अपि प्रयुज्यते किल वेदे, बहुवचने एव। अस्तु, तर्हि तत्र पञ्चस्विति मूले किमुक्तं पश्यामः। व्याख्यात्रा तु पञ्चस्सु इति किमपि वदन्नस्ति। नैव अयं विषयः अग्रिमः नैव मूले अस्ति। तत्र पश्यन्तु, समायाः खः इत्येव, ततः अनन्तरं पश्यन्तु किं कथयति। तेन परिजय्य लभ्य सुकरम् इत्यतः प्राक् निर्वृत्तादिषु पञ्चस्सु अर्थेषु प्रत्ययाः इति। एवं खलु? तत्र तदेव अस्य पादस्य 93तमं सूत्रं भवति। किं? तेन परिजय्य लभ्य सुकरम्। एवं खलु? नैव, तेन परिजय्य लभ्य कार्यसुकरम् इति सूत्रं भवति। तत्र कथयनस्ति, किं कथयति, इत्यतः प्राक् निर्वृत्तादिषु, निर्वृत्तादयः पञ्चप्रत्ययाः ये सन्ति, नैव, निवृत्तादिषु पञ्चसु अपि अर्थेषु, पञ्च ये अर्थाः वर्तन्ते, प्रत्ययाः न अर्थाः ये भवन्ति, तेषु प्रत्ययाः भवन्ति इति कथयति व्याख्याता। तेन निवृत्तम् इति एकः अर्थः। तमधीष्टः, भूतः, भृतः, भावी, एते च चत्वारः अर्थाः, आहत्य पञ्च भवन्ति इति। एवं खलु? तेन निवृत्तमिति एकः अर्थः, तम् अधीष्टः इति द्वितीयः, तं भूतः इति तृतीयः, तं भृतः इति चतुर्थः, तं भावी इति पञ्चमः इत्यर्थः। येषां यथायोगम् अन्वयः, एते यथायोगं, यथा सूत्रं
प्रवर्तन्ते इति भावः। एवं खलु? समायाः खः इति। अपि च विकल्पेन तत्र रूपद्वयं सिद्धं भवति। द्विसमीनः, द्विसमीकः। सम्यक्। खप् प्रत्यये पक्षे द्विसमीनः इति रूपं भवति। तर्हि कथं विग्रहः? तत्र एवं किल, द्विसमया निर्वृत्तम् इति विग्रहः। द्विसमाम् अधीष्टः, द्विसमां भूतः, द्विसमां भृतः, द्विसमां भृतः, द्विसमां भूतः, द्विसमां भावी इत्येतेषु अर्थेषु प्रकृते खप् प्रत्ययः। खप् प्रत्यये पक्षे तस्य खस्य ईनादेशः भविष्यति। द्विसमा ईन, तत्र मकारोत्तरवर्तीयः आकारः तस्य लोपः। द्विसम ईन, द्विसमीन। सुप्रत्ययः सस्य रुत्वविसर्गे सति द्विसमीनः इति रूपं सिद्धं भवति। सम्यक्। एवञ्च पक्षे ठञ् भवति, तस्य इकादेशः। एवं खलु, द्विसमा इक आदिवृद्धि, द्वैसमा इक आलोपः यस्य चैत्यनेन द्वैसम इक द्वैसमिक सुप्रत्ययः सस्य रुत्वविसर्गे सति द्वैसमिकः इति रूपं तत्र सिद्धं भवति। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति एवम्। रात्र्यः संवत्सराच्च इति। तत्र सूत्रस्य पदपरिचयम् आदौ प्राप्नुमः। तत्र रात्र्यः संवत्सरात् इति एकं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। च इति अव्ययपदं भवति। रात्र्यः संवत्सरात् इत्यत्र समाहारद्वन्द्वः भवति। कथं? रात्रिश्च अहश्च संवत्सरश्च रात्र्यः संवत्सरं, तस्मात् रात्र्यः संवत्सरात् इत्येवं रीत्या पञ्चमी विभक्तेः तत्र एकवचनम् इत्युक्तं। च इति अव्ययम्। एवं किल? किं किम् अनुवर्तते? तत्र मूले उच्यते किं? द्विगोः इत्येव। द्विगोर्वा इत्यस्मात् द्विगोः इति अनुवर्तते इति। प्रकृते समायाः खः इत्यस्मात् खः इत्यनुवर्तते। सम्यक्। तमाधीष्टो भृतो भूतो भावी इत्यस्मात् सूत्रात् इति समग्रमपि पदमनुवर्तते। ततः कालात् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र यथावत् लभ्यन्ते। सम्यक्। ततः सूत्रार्थः उच्यमानः वर्तते व्याख्यात्रा। तत्र पश्यन्तु। रात्रि अहन् संवत्सर एतदन्तात् द्विगोः, त्रयः शब्दाः खलु अत्र पठिताः। रात्र्यः संवत्सर कथयति? एतदन्तात् द्विगोः नाम तादृशः द्विगुः यः एतदन्तः स्यात्। निर्वृत्तादिषु अर्थेषु निर्वृत्तः, तेन निर्वृत्तः तमधिष्ठो भृतो भूतो भावी इति पञ्च अर्थाः स्मारिताः खलु मध्ये। अर्थेषु खो वा स्यादित्यर्थः। खप् प्रत्ययः विकल्पेन भवति इति। पक्षे ठञ् इति सूत्रस्य अर्थः। अग्रे उच्यते तदेव। खप् प्रत्ययः गतसूत्रादेव अनुवृत्तः। अपि च वाग्रहणं चाग्रहणसामर्थ्यः तत्र ठञः अपि कर्षणं भवति इति भावः। उत्सर्गस्य ठञः अपि विधानं भवति इति अर्थः। समीचीनं। प्रथमतया उदाहरणं प्रदत्तं किं? द्विरात्रीणः इति। तत्र कथयति द्वाभ्यां रात्रिभ्यां निर्वृत्तः द्वे रात्री अधीष्टः भृतः भूतः भावी वा इत्यस्मिन् अर्थे तत्र
द्विरात्रि इत्यस्मात् शब्दात् एवं खलु। तत्र खप् प्रत्ययः, तस्य स्थाने ईनादेशः। द्विरात्रि ईन, यस्य चैतन्येन इलोपः। द्विरातृ ईन, द्विरात्रीण, नकारस्य णत्वं भवति द्विरात्रीण। ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति द्विरात्रीणः इति रूपं सिद्धं भवति। सम्यक्। पक्षे ठञ् भवति इत्युक्तम्, अतः ठञः पक्षे द्विरात्रि ठञ्, द्विरात्रि इक आदिवृद्धिः, द्वैरात्रि इक इलोपः, तत्र द्वैरातृ इक द्वैरात्रिक, सुप्रत्ययः सस्य ऋत्वे विसर्गे सति द्वैरात्रिकः इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अग्रे उच्यते एवमग्रेपि यथायोगं ज्ञेयम् इति। अग्रेपि यथायोगं नाम यथा सूत्रं, यथा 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 सूत्रेण यस्य यस्य प्रत्ययस्य योगः वर्तते सः ज्ञेयम् इति भावः। द्विहीनः द्वैयह्निकः इति खलु। इदानीं रात्र्यन्तस्य उदाहरणं दत्तम्। इदानीं द्विहीनः इत्यस्य अहशब्दस्य अहन् शब्दान्तस्य द्विगोः उदाहरणम् अधुना प्रस्तूयमानं वर्तते। कथयति द्वाभ्याम् अहोभ्यां निर्वृत्तः, द्वे अथवा अन्यान् अपि अर्थान् कथयन्नस्ति, अथवा द्वे अहनी अधीष्टः इत्याद्यर्थेषु आदिशब्देन भृतः भूतः भावी एतेपि अर्थाः ग्राह्याः। द्वे अहनी अधीष्टः इत्यादिषु अर्थेषु तद्धितार्थ इति द्विगोः, तद्धितार्थोत्तरपदसमाहारे च गते उदाहरणेपि समासः एतेनैव कर्तव्यः, द्विगुसमासः। खप् प्रत्ययः समीचीनं। ततः का स्थितिः? द्व्यहन् ख द्व्यहन् ईन अह्नष्टखोरेव इत्यनेन टिलोपः द्व्यह् ईन द्व्यहीन, सुप्रत्ययः सस्य ऋत्वे विसर्गे सति द्व्यहीनः इति रूपं तत्र भवति सिद्धं। समीचीनम्। अग्रे उच्यते समाहारद्विगोस्तु न खः इति। समाहारद्विगोः ख प्रत्ययः न भवति इति। टचि कृते अहन् शब्दाभावात् इति। यथा समाहारद्विगौ तत्र टच् क्रियते, टचि च सति अहन् शब्दः न तिष्ठति, अह इति अन्ते श्रूयते, अतः खप् प्रत्ययः न भवति इति कश्चन विशेषः उक्तः। अस्तु। द्वितीयः समाहारद्विगुः चेत् आमाम् अयं तद्धितार्थद्विगुः वर्तते, समाहारद्विगुः न वर्तते। तद्धितार्थद्विगौ समाहारद्विगौ च अस्ति भेदः, स च अस्माभिः समासेषु पठितः भवतु। ततः तत्र ठञः पक्षे उदाह्रियते द्व्यहन् शब्दात् द्वयह्निकः इति कथयति। अह्नष्टखोरेव इति नियमान्न टिलोपः, प्रकृतिप्रत्ययः कः? ठञ्, तस्य कः आदेशः? इकादेशः, एवं खलु। अतः प्रकृते तत्र अह्नष्टखोरेव इति नियमानुसारेण प्रकृतिटिलोपः न भवति। कथयति किन्तु किन्त्वल्लोपः नाम अल्लोपः भवति, अह्नादेशो वा, अल्लोपः भवति अह्नादेशः वा भवति इत्युच्यते। तर्हि अल्लोपे सति तदेव अकारस्य लोपः भवति खलु। तत्र केन? अल्लोपोनः इति किल। द्वयह्निक द्वयह्निक, सुप्रत्ययः सस्य ऋत्वे विसर्गे सति द्वयह्निकः इति रूपं सिद्धं भवति। अह्नादेशः कृतश्चेदपि भत्वात् अकारलोपः भविष्यति। द्वयह्निकः द्वयह्निक, तत्रापि अह्नादेशे सत्यपि इदमेव रूपं लप्स्यते, अतः एकमेव रूपं मूले प्रदर्शितं द्वयह्निकः। आदिवृद्धिस्तु भवत्येव, यथा ठञ् परतः वर्तते तत्र स च ङित् वर्तते, तद्वयह्निकः इति रूपं सिद्धं भवति। सम्यक्। अग्रे कथयति नैवाभ्याम् इत्यच्, नैवाभ्यां पदान्ताभ्यां
पूर्वोक्ताभ्यामैच्। एवं खलु प्रकृते ठञ् चेत् ठञ् चेत् आदिवृद्धिर्न भवति। द्वि तर्हि तु द्वि द्वै द्वय्यन्निक इति तत्र तदेव प्रकृते अच् इति तु एतेन असङ्गतमुक्तम्। इत्यैच् ऐच् इति वक्तव्यम्। अच् इति अथवा लेखनदोषः एषः वर्तते। एवं किल? सत्यं प्रकृते द्वय्यह्निक इत्यत्र वृद्धिं प्रबाध्य ऐच् एव भवति। एचो एव क्षन्तव्यः। नैवाभ्यां पदान्ताभ्यां पूर्वोक्ताभ्यामैच् इति व्याख्यायां दोषः जातः अस्ति लेखने। तत्र इत्यैच् इति क्रियताम्। इत्यच् इति तु अशुद्धं। यतः अच् न तेन विधीयते, न ऐच् विधीयते। प्रकृते च प्रसङ्गानुरोधेन ऐ इत्यस्य आगमः भविष्यति। तत्र द्वय्यह्निकः इति रूपं सिद्धं भवति। एवं खलु? समीचीनं। ततः कथयति ननु द्विहीन इत्यत्र अग्रे कश्चन विचारः उपस्थाप्यमानः वर्तते। द्विहीन इत्यत्र तद्धितार्थ इति द्विगुसमासे कृते तद्धितार्थोत्तरपदसमाहारे च। एवं खलु? कृते कथयति रात्र्यः संवत्सराच्च इति खं बाधित्वा नाम खप् प्रत्ययं प्रबाध्य राजाः सखिभ्यश्टच् इति टचि। एवं खलु? तेन टच् भवति। अह्नोह्न एतेभ्यः इति अह्नादेशे तस्य स्थानिवत्वेन अहन् शब्दत्वे अपि टजन्तस्य तदभावात् रात्रिः संवत्सराच्च इति खप् प्रत्ययः न स्यात्। एवं खलु? नाम खप् प्रत्ययस्य विधाने अत्र आपत्तिः प्रकट्यमानः वर्तते। कथयति कृतेपि खप् प्रत्यये द्वयहीनः द्वयह्नीन रूपं किं साधितम् अस्माभिः? द्व्यहीनः इति। द्व्यह्नीन द्व्यह्नीन इति स्यादिति आह। अयं पूर्वपक्षः सुष्ठु बुद्धौ स्थापनीयः। नाम मूले पङ्क्तिः वक्ष्यते किं समासान्तर्विधेरनित्यत्वान्न टच् इति यदुच्यमानं वर्तते तद्विषये चर्चा अस्ति अत्र। नाम टच् समासान्तः न भवति। समासान्तविधेः अनित्यत्वात्। समासान्तर् इति न समासान्तविधिः यः वर्तते सः अनित्यः। तस्य अनित्यत्वात् प्रकृते टच् न भवति इति भावः। समीचीनं। तदेव कथयति तत्र पुनः पश्यन्तु। ननु इत्यतः आरभ्य ननु द्व्यहीन इत्यत्र तद्धितार्थ इति द्विगुसमासे कृते रात्रिः संवत्सराच्च इति खं बाधित्वा। एवं खलु? द्विगुसमासः वर्तते रात्रिः संवत्सराच्च इति रात्रिः संवत्सराच्च इति यत् सूत्रम् अधुनैव पठितम् अस्माभिः। खं बाधित्वा परत्वात् राजाः सखिभ्यश्टच्। अयमपि समासान्तः पञ्चमाध्यायस्थः चतुर्थे पादे वर्तते। अतः परत्वात् टच् स्यात्। कथयति टचि अह्नोन्न एतेभ्यः इति अह्नादेशे नाम अह्नादेशः स्यात्। अह्नादेशे तस्य स्थानिवत्वेन अहन् शब्दत्वे अपि आदेशः कः? अह्न। स्थानिकः अहन्। अहन् धर्मः अहन्न इति आदेशे आरोप्यते। आदेश कथयति अहन् शब्दत्वे अपि टजन्तस्य तदभावात् टजन्तस्य तस्य अभावात् नाम टचः अभावात् रात्रिः संवत्सराच्च इति खप् प्रत्ययः न स्यात्। खलु? रात्रिः संवत्सराच्च इत्यनेन खप् प्रत्ययस्य प्रवृत्तिः न स्यात्। कृतेपि खप् प्रत्यये यदि खप् प्रत्ययः क्रियेत तर्हि द्व्यह्नीन इति स्यात् इति आह। द्व्यह्नीन इति उदाहरणं स्यात्। एतं पक्षं पुनः एकवारं स्वीकृत्य अत्र विमर्शं कृत्वा पुनः वयम् अग्रे समाधानमत्र कथयिष्यामः।
यतः अस्य पुनः सूक्ष्मतया किञ्चित् चिन्तनम् अपेक्षितं, तद् अग्रिमे पाठे विचारयिष्यामः। मङ्गलं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तद्धितेषु ठञधिकारस्य कालाधिकारप्रकरणस्य अयम् अस्माकं तत्र द्वितीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।